वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ। गतासु कक्षासु अस्माभिः दृष्टं यत् राजा दिलीपः वसिष्ठाश्रमं प्रति आगतवान् अस्ति। यदा वसिष्ठमहर्षिणा पृष्टं भवतः राज्ये सर्वं कुशलम् अस्ति न वा, तदा तद् उत्तरदातुं राजा दिलीपः प्रभवति। सः वदति, राज्ये भवतः आशीर्वादेन सर्वं कुशलं वर्तते, किन्तु भवतः या पुत्रस्नुषा वर्तते, स्नुषा या अस्ति, पुत्रवधू या अस्ति, तस्यां वध्वाम् अहम् आत्मसदृशः पुत्रं द्रष्टुं न पारयामि। एतावता पुत्रः न दृष्टः इति कृत्वा मम मनसि महान् खेदः अस्ति इति दिलीपेन निरूपितं। सः खेदः मम मनसि एव अस्ति इति न, किन्तु मम पितरः अपि ये पितृलोके वसन्ति ते अपि पिण्ड इत्यादिकं जलपानं यथेष्टं न कुर्वन्ति इति दिलीपः निरूपितवान्। तथा बहु वर्णनं सः करोति, कथमहं भामि, पितृऋणम् अहम् एतावता न प्रत्यार्पितवान् इति कृत्वा मम मनसि तदपि खेदः। देवऋणमपि यज्ञे यागादिकं कृत्वा तस्य अहं किमपि कर्तुं पारयामि। ऋषिऋणमपि अहं करोमि, अध्ययनं करोमि, अध्यापनं करोमि, किन्तु पितृऋणं कथं साधयामि तस्य कृते किमपि नास्ति। यथा पुत्र न भवति चेत् पितृऋणात् अहं मुक्तः न भविष्यामि। यज्ञादिकं करोमि इति कृत्वा तेन आनन्दी अहं भवामि, किन्तु एतद् दुःखं तु सदैव पीडयति इति तेन उक्तं। तस्य कृते पुनः दिलीपः वदति, भवान् साक्षात् विधातुः पुत्रः, मानसपुत्रः इति कृत्वा भवन्तः एव किमपि मम कृते किमपि कर्तुं पारयन्ति इति कृत्वा कृपया यथा यच्छक्यं तत्सर्वं भवान् करोतु इति। तस्मात् मुच्चे यथा तात, यथा अहं मुक्तः भविष्यामि एतस्मात् दुःखात्, तथा किमपि भवन्तः एव संविधातुम् अर्हसि, भवान् एव किमपि कर्तुं पारयसि इति कृत्वा दिलीपः निवेदयति। वदति च, यदा कदापि इक्ष्वाकूणां वंशे संकटानि आगतानि अथवा दुर्गाणि आगतानि, आपत् आगता, तदा तदा भवतः सिद्धयः एव, नाम भवान् एव तत्र सर्वं साधयितुं प्रयतते इति कृत्वा एतत् दुःखमपि भवान् एव प्रयत्नेन निवारयतु अथवा निवारणस्य उपायं वदतु इति एतावता अस्माभिः दृष्टं, तत् दर्शयामि। तस्मात् मुच्चे यथा तात, हे तात, यथा अहं मुच्चे, येन कारणेन, यैः प्रकारैः अथवा येन कारणेन अहं मुच्चे, मुक्तो भविष्यामि दुःखात्, तत्सर्वं संविधातुं नाम कर्तुम् अर्हसि, तथा कर्तुम् अर्हसि इति अर्थः। यतो हि इक्ष्वाकूणां दुरापेर्थे त्वदधीना हि सिद्धयः, सर्वाः सिद्धयः भवतां सकाशे सन्ति। यदा यदा दुःखम् आगच्छति, दुःखस्य सिद्धिः नाम दुःखस्य विनाशः कर्तुं भवान् एव सिद्धः अस्ति इति अपि अर्थः कर्तुं शक्यते। अस्तु, इदं सर्वं उक्तमासीत्। हे तात, ओ कुलगुरु वशिष्ठ, तस्मात् नाम पैतृकऋणात् नाम पितृऋणात् यथा मुच्चे मुक्तः भविष्यामि तथा संविधातुं कर्तुम् अर्हसि। हि नाम सिन्स्, यस्मात् कारणात् इक्ष्वाकुवंशानां तद् राजत्वात्, तत्र तु प्रत्ययः अस्ति, इक्ष्वाकूनां दुष्प्राप्ये अर्थे
सिद्धयः त्वद् अधीना भवन्ति, त्वदायत्ताः भवति। यदि तत्र किमपि दुष्प्राप्य किमपि भवति, भवान् एव सिद्ध्या तत् साधयितुम् अस्मान् किं साधयितुं भवान् प्रयत्नं करोति इति तैः उक्तं। ततः अधुना एतदस्माभिः एतदुपमा दीयते, यथा अनिर्वाणः येन स्नानं न कृतं, स्नानं गजानां कृते दन्तीनां कृते अतीव रोचकक्रिया वर्तते, तेभ्यः अधिकं यद् रोचते तत् स्नानम् इति कृत्वा ते स्नानात् बहिर्यान्ति, नदीतः बहिः अपि यान्ति, पुनः किं कुर्वन्ति, पुनः करेण नाम शुण्डेन पुनः गर्तात् पङ्कमित्यादिकं पुनः स्वीकुर्वन्ति, धूलिकणानि स्वीकुर्वन्ति, स्वशरीरे पुनः स्थापयन्ति। गजस्नानम् इति शास्त्रेषु प्रसिद्धं, गजशुचिः इति उच्यते। नाम जनाः किं कुर्वन्ति, गङ्गां गच्छन्ति, स्नानादिकं कुर्वन्ति, गङ्गादिकं तीर्थस्थानं यद्वर्तते तत्सर्वं पवित्रीकरोति इति उच्यते खलु। अस्माकं सदृशाः तत्र गच्छन्ति, स्नानमपि कुर्वन्ति, कस्मात् कारणात् कुर्वन्ति, पापात् निवृत्तिः भवेत् इति मनसि निधाय स्नानं कुर्वन्ति, पुनः आगत्य पापमेव कुर्वन्ति इति कदाचित् तत्र न्यायः वर्तते। तेन न्यायेन गजः किं करोति, तत्र गच्छति, यथेष्टं स्नानं करोति, पुनः स्नानस्य अपेक्षया सह पुनः धूलिकणानि उत्थापयति, स्वशरीरे स्थापयति, पुनः स्नानं प्रति गच्छति। यस्मात् तेभ्यः गजेभ्यः स्नानं बहु रोचते इति तत्र कथा वर्तते, प्रसिद्धं वर्तते। किन्तु यः दन्ती यः हस्ति अनिर्वाणः वर्तते, स्नातः तेन स्नानं न कृतं, स्नानीयं यदस्ति तद् न कृतम्, अधुना सः बन्धितः अथवा बद्धः यः हस्ति, स्तंभ आलानम् इति शब्दः उपयुक्तः, यत्र तस्य बन्धनं क्रियते, आलानं, तत्र बद्धः हस्ति यथा दुःखम् अनुभवति तथा अहं पितृऋणकारणात् दुःखम् अनुभवामि, असह्यपीडं। तस्य कृते श्लोकः एवमस्ति, पश्यन्तु। असह्यपीडं भगवन् ऋणम् अन्त्यम् अवेहि मे, अन्त्यं यद् ऋणम् अस्ति पितृऋणं, तस्मात् अवेहि नाम मम रक्षां कुरु, क्षम्यताम्, अवेहि इत्यस्य अर्थः अत्र जानीहि अवगच्छ इति अस्ति। भवान् अवगच्छ, भवान् जानीहि मम दुःखम्, अन्त्यं दुःखम्, असह्यपीडम्, अन्त्यं ऋणं भवान् अवेहि। कथम् इव उच्यते, अरुन्तुदम्, अरुन् नाम यद् हृदयं तुदति, मर्मस्पृक् यद् वर्तते, आलानं निर्वाणस्य दन्तिनः, आलानम् इव दन्तिनः, अनिर्वाणस्य दन्तिनः आलानम् इव मम अपि पीडा भवति। तस्य कृते यदा आलानस्य पीडा, तथैव मम कृते पितृऋणस्य पीडा इति उक्तम्। अधुना दिलीपेन यत् वक्तव्यमासीत् तत्सर्वम् उक्तं। तद् अनन्तरं वस्तुतः अधुना कारणान्वेषः कर्तव्यः। केन कारणेन दिलीपः पुत्रं न प्राप्तवान् एतावता। महिष्यः तु बहव्यः सन्ति, किन्तु एकाभ्यः अपि एकस्यै अपि न, एकस्याः अपि सः पुत्रं न प्राप्तवान्। वैयाकरणिकाः सर्वं शब्दमेव तत्र मनसि स्थापयन्ति। एकस्मै इति पुल्लिङ्गे वर्तते, एकास्यै इति भवेत्, एकास्यै। महिष्याः पुत्रः न जायते, पंचमी करणीया, क्षम्यताम्, एकस्याः इति वक्तव्यम्। एकस्याः अपि महिष्याः पुत्रः न जायते इति कृत्वा दुःखितः राजा नाम अधुना कारणं किम् अस्य, तद् अन्वेषणम् अधुना करणीयं। तद् उपायः तत् पितृऋणात् मुक्ति उपायः सः अधुना राजा वशिष्ठः, कुलगुरु वशिष्ठः बोधयति। तत् कथं किं कृत्वा सः साधयति सर्वम् उच्यते। इति विज्ञापितो राज्ञा
ध्यानस्तिमितलोचनः क्षणमात्रं ऋषिस्तस्थौ तमिन इव रदः। उपमा दीयते, रदः उपमा वर्तते, तस्य ध्यानं कीदृशम् अस्ति इति विज्ञापितः, ज्ञापितः एवं बोधितः। केन बोधितः? राज्ञा बोधितः, राज्ञा विज्ञापितः। इति शब्देन यत्पूर्वं राजा दिलीपेन राज्ञा दिलीपेन उक्तं तत् सर्वं स्मर्तव्यं। कथम् अहं सफर करो दुःखम् अनुभवन् भवामि तत्सर्वं स्मर्तव्यम् अत्र इति विज्ञापितः राज्ञा। देयर आफ्टर व्हाट ही डिड, कुलगुरु वशिष्ठः ध्यानस्तिमिललोचन, तेन ध्यानं कृतं। ध्यानं कथं कृतं? स्तिमितलोचनं, नयने तेन निमीलिते निमीलनं कृतवान् कुलगुरु वशिष्ठः। कियत् कालम्? आर्स् एंड आर्स् वा न, क्षणमात्रं। यतो हि ते त्रिकालज्ञाः भवन्ति ऋषयः। भूतकाले वर्तमाने किं अस्ति, भूतकाले किम् अभवत्, भविष्यकाले किं भविष्यति, सर्वं ते जानन्ति एव। किन्तु भूतकाले अस्य विषये किम् अभूत् इति कृत्वा स्मर्तव्यं खलु इति कृत्वा तेन नेत्रे निमीलिते। ततः किं? ततः क्षणमात्रं सः स्मरणं कृतवान् अथवा ध्यानं कृतवान्। सः ऋषिः तस्थौ, ध्याने सः तस्थौ, तस्थौ नाम सः स्थितवान्, किञ्चित् कालं सः मौनम् अथवा ध्याने स्थितवान् इति अर्थः। ततः सः कीदृशः दृश्यते? उच्यते सुप्तमिनः इव रदः। अधुना तस्य ध्यानस्य अवस्था या भवति, किं भवति? यदा वयं किमपि चिन्तयन् भवामः, अस्माकं नेत्रबिन्दुः यः भवति सः इतस्ततः तस्य क्रिया किमपि प्रचलति। अधुना दिलीपस्य ध्यानं तथा नास्ति, सः अतीव शान्त, तस्य नेत्रबिन्दुः अपि इतस्ततः न गच्छति ध्याने। कथं? यथा हृदे, हृदे नाम इन pond, or we can say another word for pond is rada, kasar. So when there is no movement of fishes, right, that time that rada, that pond become very calm. In the similar way, his eyes or his dhyana avastha is like that rada where there is no movement of his eyes etc. सुप्त मीन, अभी क्यों सारे के सारे जो मीन हैं, जो भी फिशेस हैं, वो शांत हो गए, सुप्त हो गए, सो गए हैं। उनके शयन क्रीड़ा के कारण अभी हृदय में कुछ तरंगे वगैरह जो भी हैं वो नहीं है, बहुत शांत है। हाँ, उस प्रकार महर्षि जी ने अभी तक क्या किया है? ध्यान किया है। उसके बाद अभी तो यहाँ तो कारणान्वेष अभी तक नहीं किया और उपाय भी अभी तक नहीं बताया, उसके लिए आगे बताने वाले हैं, हमें थोड़ा सा वेट करना पड़ेगा। अभी इसका देख लेते अर्थ। इति राज्ञा विज्ञापितः ऋषिः, कीदृशः ऋषिः? ध्यानस्तिमितलोचनः ऋषिः। किं कृतवान् सः? क्षणमात्रं ध्यानं कृतवान् इत्यर्थः। तेन ध्यानेन सः कीदृशः? उपमा का उपमा दीयते? उच्यते सुप्तमीनः इव हृदः सः वर्तते। किञ्चित् कालमेव सः ध्यानं कृतवान् इति अर्थः। किन्तु ध्याने तस्य मुद्रा कथं भवति, ध्यानमुद्रा कथं भवति, तत्सर्वम् अत्र विज्ञापितं महाकवि कालिदासेन। इति राज्ञा विज्ञापित। अधुना एते श्लोकाः बहु सरलाः, तत्र किमपि वैशिष्ट्यं नास्ति इति कृत्वा एकेन पङ्क्त्या एकया पङ्क्त्या भाष्यं समापितं मल्लिनाथेन। इति एव इन दिस वे राज्ञा बाय किंग विज्ञापितः बोधित मेड अंडरस्टूड ऋषिः हु विज्ञापितः ऋषि वशिष्ठः किं कृतवान्? ध्यानेन स्तिमिते लोचने यस्य, ध्यान कारणात् यस्य लोचनं स्तिमितं जातं। ध्यानस्तिमित लोचनः निश्चल अक्षः, यस्य अक्षः नाम नेत्रं निश्चल वर्तते, स्थिरः
स्थिरम् अस्ति तादृशः सन् क्षणमात्रं सः अधुना तस्थौ तस्याम् अवस्थायां स्थितः अभूत् इति अर्थः। कीदृशः स्थितः अभूत्? सुप्तमिनः इव, सुप्तमिनः रदः इव। यस्मिन् हृदे यस्मिन् कासारे मीनाः सुप्ताः तद्वत् इति अर्थः। अस्तु, then what did he say? Why Dilipa was not getting sun? So now he is going to see that in dhyanavasthayam. So pashyat pranidhanena santate karanam bhavitatma bhuvo bhartuhu athainam pratyabodhayat. सः दृष्टवान् कारणं, सः स्तंभ कारणं दृष्टवान् अपश्यत्, ततः अनन्तरं कृत्वा किं कृतवान्? सः प्रत्यबोधयत्. he told whatever was the reason. Okay, so सः अपश्यत्, क्रियापदम् अपश्यत्, कर्ता सः। तत्र यदा यदा वयं श्लोकं पश्यामः, मया पूर्वं न उक्तं कदाचित्, तत्र सर्वदा दण्डान्वयः खण्डान्वयः इति अन्वयद्वयं भवति। अस्मिन् विषये कदाचित् अहम् अग्रिमे सर्गे एव वदिष्यामि, अधुना तु अहं शीघ्रं गन्तुम् इच्छामि। स्मारयन्तु कदापि यदा कदाचित् द्वितीये सर्गे वयं भवामः, यदि पठामश्चेत् तदा स्मारयन्तु दण्ड अन्वयः कथं भवति, खण्डान्वयः कथं भवति, तयोः व्यत्यासः अथवा भेदः कः, तस्मिन् विषये सम्यक् पश्यामः। अस्तु, अपश्यत् सः, सः अपश्यत्, ही सॉ। कथम् अपश्यत् अथवा केन अपश्यत्? उच्यते प्रणिधानेन। प्रणिधानेन उच्यते ध्यानेन एव। प्रणिधान नाम भवन्तः स्मरन्ति एव, योगसूत्रादिकं यदि जानन्ति चेत् प्रणिधान इत्यादि शब्दः श्रुतः स्यात्। ध्यानेन, मेडिटेशन, प्रणिधानम। कः सः? कः? भावितात्मा। भावितात्मा इत्यस्य अर्थः भवति आत्मा नाम यस्य अंतःकरणं भावितं। भावितं नाम शुद्धं जातम् अस्ति, शुद्धात्मा इति तस्य अर्थः। सः शुद्धात्मा, सः भावितात्मा प्रणिधानेन अपश्यत्। किम् अपश्यत्? स्तंभकारणम् अपश्यत्। स्तंभकारणं नाम स्तंभ इत्यस्य अर्थ भवति स्थगनं, रोधनं। कस्य रोधनं? सन्ततेः विसर्गस्य, तत्र विसर्ग विसन्ततेः इति रूपं भवेत्, टाइपो वर्तते। सन्ततेः स्तंभकारणं सः अपश्यत्। अस्तु, कस्य सन्ततेः? उच्यते भर्तुः। भर्ता इत्यस्य षष्ठी विभक्ति। भर्तुः, वन हू डज भरण पोषण। ओके, भर्ता, ही इज भर्ता ऑफ व्हाट? उच्यते भुवः भर्ता। भुवः नाम भूम्याः भर्ता। भुवः भर्तुः सन्ततेः स्तंभकारणं सः भावितात्मा वशिष्ठः, कुलगुरु वशिष्ठः अपश्यत्। ही सॉ whatever was the reason of not getting sun, that karanam he saw. Then thereafter what he did? Atha, thereafter enam rajanam dilipam saha pratyabodhayat. Again he informed that whatever was the reason. So this is simple. Now let's finish this commentary also. Saha munihi pranidhaneन bhavitatma. So both way we can do anvaya. He became bhavitatma, he became shuddhatma. Why? Because he used to practice meditation. Pranidhanena bhavitatma इति अपि कर्तुं शक्यम्। अथवा सः भावितात्मा मुनिः प्रणिधानेन कारणम् अपश्यत् इति अपि कर्तुं शक्यते। तृतीया वर्तते करणे अपि स्थापयितुं शक्नुमः। एकस्मिन् वाक्ये तस्य शुद्धिकारणम् इति कृत्वा प्रणिधानेन इति वक्तुं पारयामः। अथवा सः कारणम् अपश्यत्
कारणस्य कृते करणं किम् आसीत्? प्रणिधानं ध्यानम् इति अपि कर्तुं शक्यम्। अस्तु, यत्किमपि भवन्तः इच्छन्ति तत् स्वीकुर्वन्तु। सः प्रणिधानेन भावितात्मा भुवः भर्तुः सन्ततेः स्तम्भकारणम् अपश्यत् चेत् भावितात्मा शुद्धान्तकरणः पुरुषः, भुवः नाम भूम्याः, भर्तुः नाम भरणपोषकः नाम नृपतिः, नृपः तस्य नृपस्य नृपतेः, सन्ततेः सन्ततेः पुत्रादिकं या सन्तति वर्तते तस्य सन्ततेः तस्याः सन्ततेः स्तम्भकारणं संतान प्रतिबंधकारणं, स्तंभ नाम प्रतिबंध, संतान प्रतिबंध कारणम् अपश्यत्, दृष्टवान् इति अर्थः। अथ अनन्तरम् एनं नृपम् एनं दिलीपं प्रत्यबोधयत् ज्ञापितवान् इति अर्थः। किं ज्ञापितवान्? स्वदृष्टं, स्वेन यद् दृष्टं ध्याने तत् निवेदितवान्, तत् ज्ञापितवान् इति अर्थः। अस्तु, अत्र किमपि व्याकरणवैशिष्ट्यम् अस्ति वा? अस्ति। गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मा कर्मकाणाम् अणिकर्ता सनौ इति सूत्रम् अस्माभिः अधीतं खलु। गति बुद्धि इत्यादि के अर्थे तत्र कर्तुः कर्मत्वं भवति। द्विकर्मक धातवः दृष्टा खलु, तत्रापि अयं विषयः आसीत्। गतिबुद्धिप्रत्यवसानार्थ अत्र किं भवति? एनम् इति अपि एकं कर्मकारकं वर्तते, तथा स्तंभकारणम् इति अपरं कर्मकारकं वर्तते। तत् कथं भवति इति कृत्वा गतिबुद्धिप्रत्यवसानार्थ एनं ज्ञापितवान्, तत्र ज्ञानम् अस्ति खलु, सः बोधितवान् खलु इति कृत्वा कर्मणः द्वितीया कृता। अस्तु, एतत् सर्वं स्पष्टं खलु। अग्रे किं कारणं वदति सः? तस्मिन् विषये उच्यते। भवन्तः अपि श्लोकं वदन्तु। पुरा शक्रमुपस्थाय तवोर्विं प्रतियास्यतः आसीत् कल्पतरुच्छायाम् आश्रितासुरभिः पथि। प्रतियास्यतः किमपि स्मरन्ति वा? प्रति कर्म प्रवचनीयं स्मरन्तु। भवन्तः उदाहरणानि पश्यन्तु। ततः अत्र किं सूत्रम् अस्ति इति भवतः पुस्तके भवन्तः स्थापयितुं पारयन्ति, लेखितुं पारयन्ति। केन सूत्रेण द्वितीया, प्रति इत्यस्य कः अर्थः, किमर्थं क्रियापदेन सह प्रतिशब्दः न नियुक्तः इति सर्वं पश्यन्तु। अस्तु, कारणं किं? पुरा शक्रम् उपस्थाय तव ऊर्विं प्रति यास्यतः आसीत् कल्पतरुच्छायाम् आश्रिता सुरभिः पथि। अस्तु, पश्यामः। अन्वयः एवम् अस्ति। पुरातनकाले सर्वोविम, that's the karma pravachaniya. Here karma pravachaniya. Prati. ओके। हाँ, पुरा शक्रम उपस्थाय, शक्रम नाम इंद्रम, इंद्रस्य अपरं नाम अस्ति शक्र। शतं कृत्वा, शतयज्ञादिकं कृत्वा यः स्थानं लभते सः शक्रः। इति कृत्वा यः कोऽपि शतयज्ञादिकं यागादिकं करोति सः शत्रुवदेव भवति अस्य कृते। तदेव अग्रे आगमिष्यति, कथा आगमिष्यति। चतुर्थे सर्गे साक्षात् अयं दिलीपपुत्रः यः रघुः भवति खलु, इन्द्रेण सह युध्यते। सः युद्धं करोति, इन्द्रं प्रसन्नं करोति। ततः यत् किमपि धनं सः प्राप्नोति, सर्वं धनं सः अश्वमेधयागे सर्वं ददाति, अकिञ्चन भवति। तस्य सकाशे रूप्यकम् अपि न भवति, किमपि न भवति। तद्वत् दानं ते कुर्वन्ति स्म। तथा पुनः अपरा कथा तत्र आगच्छति। तस्य परीक्षां स्वीकर्तुम् एकः ऋषिः तत्र आयाति। अस्य सकाशे धनमेव नास्ति, सः तु धनं याचते। अधुना किं करणीयं?
चेत अधुना। और अश्वमेध में क्या होता है, उन्होंने सारे राजाओं का धन कलेक्ट करते हैं, वो जितने भी राजा लोग होते हैं। तो अभी किसी राजा को मांग भी नहीं सकते कि आप इतना इतना धन दे दो, अभी तो लूट करके लाए थे सारा धन, तो आप क्या करें। तो वो निश्चय करते हैं कि मैं अभी डायरेक्टली कुबेर के ऊपर ही आक्रमण कर देता हूँ। वो बहुत रोचक कथा है, हम देखेंगे वो भी, यदि है हमारे भाग्य में तो, है ना। पहले ये कर लेते हैं अभी फिलहाल। पुरा शक्रम उपस्थाय, he had gone to serve Indra. They were friends, and all, even Dilip, Raghu, Dasharatha, Aja, they used to visit Indralok. Now you will say, "Are how can Martyalok, Mrityulokastah person can go or visit Swargaloka?" This is not regarding Kali Yuga. The story belongs to Dwapar Yuga, so it used to happen, right? So Pura Shakram Upasthaya, he had gone to visit or to serve Indra, and when Urvim Prati Yasyatah Tava. Now this is Yasyatah is Shatru Pratyanta Rupam. While you were returning, Urvim नाम पृथ्वीं, यदा भवान् पृथ्वीं प्रति आगतः नाम आगच्छन् अस्ति, आगच्छन् आसीत्, तथा वाक्यं कर्तुं शक्यम्। उर्वीं प्रति यास्यतः तव पथि, इन योर पाथ, कल्पतरुच्छायाम् आश्रिता सुरभिः तत्र आसीत् इति अर्थः। Now there were, when you was returning, or you were returning, when you were returning, right? When you were returning from Swargaloka to the earth, that time in between that path there was a cow, Surabhi, Kamadhenu, was sitting under the, or near the Kalpa Vriksha. That is the sentence. Now see what Mallinatha says. पुरा नाम पूर्वे, पूर्वस्मिन् काले, पूर्वं, पूर्वे इति न पूर्वम् इति वक्तव्यं, क्षम्यताम्। शक्रम, शक्रम नाम इंद्रम उपस्थाय, आफ्टर सर्विंग हिम, संसेव्य इति अर्थः। उर्वीं नाम पृथ्वीं प्रति, पृथ्वीं अनु इति कर्तुं शक्यम्। भुवम् उद्दिश्य यास्यतः नाम गमिष्यतः, you were returning from Swargaloka, right, towards Prithvi. So tava pathi, gamishyatah pathi, tava gamishyatah pathi, gamishyatah tava pathi. Abhi gamishyata becomes the adjective of you. Tava pathi, in your marg. Kalpataruchhayam ashrita, kalpataruchhaya तत्र किमपि न दीयते, सरलं वर्तते। आश्रिता सुरभिः कामधेनुः आसीत्, आसीत् नाम किं, तत्र स्थिता आसीत् इति अर्थः इति ज्ञातव्यम्। श्लोके तु सर्वाणि पदानि न स्थापितानि, अर्थे वयं स्मरामः। ततः किं किं चत् उपविष्टा आसीत् चेत् किं, तत्र किं दोषः कः, सा आसीत् आसीत् चेत् पुत्र निरोधस्य कारणं किम्, अधुना अत्र कारणम् उच्यते। धर्मलोपभयात् राज्ञीं ऋतुस्नातामिमां स्मरन् प्रदक्षिणं क्रियार्हायां तस्यां त्वं साधुनाचर इति कारणम्। अधुना you were returning. Why you were returning? धर्मलोपभयात् राज्ञीं ऋतुस्नातम imam smaran. Now king was remembering his beloved wife, and how to explain this now? There is a particular, later, this is the Kavya Shastram, so I can speak freely. So in Dharma Shastra, in our Dharma Shastra, our Munis etc. or our Vidwan, they say that whenever a wife is going through period, after her period, after fourth day she takes a bath, and thereafter her husband should be along with her. That is the rule. जब
ये पीरियड से जाती है, उसके बाद पति की उसको आवश्यकता होती है कुछ कारण, मतलब सहवास के लिए वो है। यदि पति वो क्रिया नहीं करता तो उसको महान दोष लगता है। जैसे कि बाल हत्या, भ्रूण हत्या करते हैं ना, वैसे महापातक का दोष उसको लगता है, अथवा गो हत्या का दोष उसको लगता है। तो ऐसा बताया जाता है जब भी पत्नी पीरियड से जाती है, उस काल से जाती है, उसको ऋतु स्नान बोलते हैं। उसके बाद उसकी जरूरत होती है, धर्मशास्त्र में वैसा नियम है। उस नियम को ध्यान में रखते हुए अपनी प्रिय पत्नी का वो स्मरण करते हुए राजा दिलीप वापस जा रहे थे, और जाते समय उन्होंने पत्नी का स्मरण चल रहा था, इसलिए बाकी क्या करना है क्या नहीं करना वो उनके दिमाग में नहीं रहा। तो क्या हुआ बीच में, प्रदक्षिण क्रियार्हायाम, मतलब जो प्रदक्षिणा करने के लिए योग्य है, जिसकी प्रदक्षिणा की जानी चाहिए, ऐसी कौन, सुरभि, तस्याम त्वम साधुनाचर, उनकी प्रदक्षिणा आपने नहीं की। That becomes the reason. That does not become a reason. After this kriya, she is going to give a curse to Dilepa. That's how you are not going to get a son. That is the reason. तो अभी इसका अन्वय देख लेते हैं। ये धर्मशास्त्र के बारे में बहुत डिटेल्स में मुझे नहीं पता, लेकिन ऐसा रूल अभी इस टीका के कारण मुझे थोड़ा सा ज्ञात हुआ है। ये सारी चीजें हमारे वेदांत में नहीं बताया जाता। ऋतु स्नानम इमाम राज्ञीम धर्मलोप भयात स्मरण, यदि मैं उनके पास नहीं रहूंगा तो धर्म का लोप होगा और मैं दोषी बनूंगा। अभी वहां न जाए तो भी दोष, और उस धर्म को पालन करने का उनका था कुछ दिमाग में कि मैं जो भी है मेरा धर्म, पति धर्म, वो पार करूं करके वो पत्नी का स्मरण करते हुए जा रहे थे। लेकिन बीच में प्रदक्षिण क्रिया अर्हायाम तस्याम त्वम साधुनाचर, उनके प्रति आपने अच्छा नहीं किया, ऐसा अर्थ है। मल्लिनाथ जी व्हाट ही सेज, ऋतु पुष्पम रजः इति यावत् रजो स्नानम इति अपि शब्दः उच्यते। ऋतुना निमित्तेन स्नाताम इति अर्थः। निमेषमेकम्। ऋतुना निमित्तेन स्नाताम ऋतुस्नाताम इमाम राज्ञीं सुदक्षिणाम धर्म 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 धर्मस्य धर्मस्य अच्छा, धर्म न धर्म ऋतु अभिगमन लक्षणस्य, ओके ओके, धर्मस्य रु इत्यस्य अर् भवति खलु। हाँ, धर्मस्य ऋतु अभिगमन, धर्मस्य ऋतु संधिर्भवति, धर्मस्य इत्यस्य अकारः प्लस ऋकारः वर्तते, अर् भविष्यति। धर्मस्य धर्मस्यर्तु इति रूपं, क्षम्यतां, धर्मस्यर्तु अभिगमन लक्षणस्य इति पुनः यणसन्धि अपि कुर्मः। गुणसन्धि यणसन्धि कृत्वा धर्मस्यर्तु अभिगमन लक्षणस्य इति। धर्मस्य ऋतु अभिगमन लक्षणस्य, अत्र धर्मस्य अर्थः कः, ऋतु अभिगमनस्य लोपात् भ्रंशात् यद्भयं तस्मात् भयात् धर्मलोप भयात् स्मरन्, पत्नीं स्मरन्, राज्ञीं स्मरन्, इमां राज्ञीं स्मरन्, किम् प्रदक्षिण क्रिया, अत्र आगच्छामः साक्षात्। प्रदक्षिण क्रिया अर्हायां प्रदक्षिणकरण योग्यायां तस्यां धेन्वां त्वं साधु प्रदक्षिणादि सत्कारं न आचरितवान् इति अर्थः। अधुना प्रदक्षिणा अर्हाः के, किनकी प्रदक्षिणा करनी चाहिए, शास्त्र क्या बताता है इसके बारे में। शास्त्र बोलता है मृदवंगम, मृदंगम, मृदंग जो वाद्य है, दैवतम जो भी देवता है, विप्रम ब्राह्मण है जो शास्त्राध्ययन करता है, घृतम जो घी है,
नवाज्यम जो है, मधु मधु जो है, चतुष्पथम जिनके 4 पैर हैं, प्रदक्षिणानि कुर्वीत, इतने सारे लोगों को प्रदक्षिणा करनी चाहिए। विज्ञातांच वनस्पतिम, और ऐसे वनस्पति जो उपयुक्त है, जो ज्ञात वनस्पति है, उनकी भी प्रदक्षिणा करनी चाहिए। ये धर्मशास्त्र का नियम है। और भी इसके बारे में, यहाँ तो गो को प्रदक्षिणा नहीं की, ये तो ठीक है। अभी यदि इनको प्रदक्षिणा नहीं करे तो दोष लगता है। इसलिए जब भी मंदिर आता है तो प्रदक्षिणा तो सब वर नहीं कर सकते। शॉर्ट में हम क्या करना चाहिए? नमस्कार करना चाहिए। गाय दिखे दूर से नमस्कार करना चाहिए, उनको जाकर के परेशान भी नहीं करना, प्रदक्षिणा करने का प्रयास नहीं करना। यदि शक्य है तो करिएगा। यदि गाय को हम पहचानते नहीं, जानते नहीं, मारने वाली है, तो प्रदक्षिणा करना हमारा धर्म नहीं है। दूर से नमस्कार कर देना उतना काफी अभी फिलहाल, है ना। ये नहीं करे तो दोष लगता है। और एक मनु जी क्या कहते हैं, हमने मनुस्मृति नहीं पढ़ी, लेकिन मल्लिनाथ जी सारी मनुस्मृति पढ़ा देंगे हमें रघु पढ़ते पढ़ते। वो बोलते हैं ऋतुकालाभिगमने मनुः एवं वदति। किम वदति? ऋतुकालाभिगामी स्यात् स्वदारा निरतः सदा। अपनी पत्नी जो ऋतु स्नान से गुजरी है उसका अभिगमन करे। हाँ, स्वदारा, दूसरे की दारा नहीं, स्वद्वारा, स्वदार, दार मतलब पत्नी। स्वदार निरतः सदा ऋतुकालाभिगामी भवेत् इति अर्थः। So that is the another kriya. And when he doesn't do that action, then Parashara Rishi says, ऋतुस्नाताम तु यह भार्यः स्वस्थः सन उपगच्छति बाल गो घ्न, मतलब हत्या, बाल हत्या गो हत्या अपराधे न विद्यते इति अर्थः। यदि वो उस समय में पत्नी के साथ अभिगमन नहीं करता तो उसको गो हत्या का या बाल हत्या का पातक लगता है। नात्र संशयः, ऐसा करके भी बोलते हैं, यहाँ संशय ही नहीं। तो इसलिए दिलीप राजा धर्म का लोप न होवे, मैं उचित काल में पत्नी का गमन करूं, ऐसा विचार मन में रखते जा रहे थे। लेकिन उनसे कुछ अपराध हो गया, जिनकी प्रदक्षिणा करनी चाहिए थी वो नहीं की। उसके कारण क्या हुआ? अगला श्लोक, अवजानासि माम यस्मात् अतस्ते न भविष्यति मत्प्रसूतिमनाराध्य प्रजेति त्वां शशाप। सा शशाप, शिकर्स, अवजानासि माम मम अपमानं करोसि, यस्मात् मम अपमानं करोसि माम अवजानासि इति कृत्वा अतः ते मत्प्रसूतिम अनाराध्य प्रजा न भविष्यति इति सा शशाप। पश्यन्तु, यस्मात् माम अवजानासि, सिंस यू आर इग्नोरिंग मी, अतः मत्प्रसूतिम अनाराध्य, मत्प्रसूतिम मम कन्याम मम पुत्रम यद भवति, मत्प्रसूतिम मेरे पुत्र, अनाराध्य उनकी सेवा किए बिना, ते प्रजा न भविष्यति, तव प्रजा न भविष्यति, तुझको पुत्र नहीं होगा, इति सा सशाप, ऐसा उन्होंने शाप किया। चलो ये भी मल्लिनाथ जी की टीका देखते हैं। यस्मात् कारणात् माम अवजानासि तिरस्करोषि, अतः कारणात् मत् प्रसूतिम मम संततिम अनाराध्य असेवयित्वा ते प्रजा न भविष्यति, आपको प्रजा उत्पत्ति नहीं होगी, इति सुरभि ताम शशाप इत्येव अर्थः। जातम् निमेषाः अपि समाप्ताः। ओम शांति शांति शांति। अद्य अत्र शाप तक रुकते हैं, आगे जाकर के क्या होता है इंटरेस्टिंग है, देखेंगे अगली कक्षा में, देखेंगे। शांति पाठ लेते हैं। ओम